दशकम् 20 वृषभयोगीश्वरचरितम्। प्रियव्रतस्य प्रियपुत्रभूतात् आग्निध्रराजादुदितो हिनाभिः त्वां दृष्टवानिष्टदमिष्टमध्ये तवैव तुष्ट्यै कृतयज्ञकर्मा अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञस्वतुल्यं सुतमर्त्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोदधाबर्हिषि विश्वमूर्ते नाभिप्रियायाम् अथ मेरुदेव्यां त्वमंशतोऽभूत् वृषभाभिधानः अलोकसामान्यगुणप्रभावप्रभाविताशेषजनप्रमोदः त्वयि त्रिलोकी भृतिराज्यभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवि गतः किलानन्दपदं पदं ते इन्द्रस्त्वदुत्कर्षकृतादमर्षात् द्ववर्षनास्मिन् अजनाभवर्षे यदा तदा त्वं निजयोगशक्त्या स्ववर्षमेन व्यददासु वर्षं जितेन्द्रदत्तां कमनीं जयन्तीम् अतो द्वहन्नात्मरताशयोऽपि अजीजनस्तत्र शतं तनूजान् येषां क्षितीशो भरतोऽग्रजन्मा न वा भवन् योगिवरा नवान्ये त्वपालयन् भारतवर्षखण्डान् सैका त्वशीतिस्तव शेषपुत्राः तपोबलाद् भूसुरभूयमीयुः उक्त्वा सुतेभ्योऽथ मुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गं स्वयं गतः पारमहंस्यवृत्तिम् अधा जडोन्मत्तपिशाचचर्यां परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सद्वनिरस्यमानः विकारहीनो विचचार कृत्स्नां महीम् अहीन् आत्मरसाभिलीनः शयुव्रतं गोमृगकाकचर्यां चिरं चरन्नाप्यपरं स्वरूपं दवाहृताङ्गकुटकाचले त्वं तापान् ममापाकुरुवाथ नाथ। श्रीकृष्ण शरणं मम गोपिका जीवनस्मरणं गोविन्द गोविन्द।